शास्त्रस्य रचना उभयदृष्ट्या क्रियते। एका तु सामाजिकव्यवस्थायाः संस्कृतेश्च संरक्षणात्मिका, यया जनाः पूर्वजानां पदचिह्नानि समनुकर्तुं शक्नुयुः। अपरा च इयं यत्ते जनाः शाश्वतीं शान्तिं प्राप्तये भवन्तु समर्थाः। रामचरितमानसे, बाइबले, कुरान प्रभृतिषु ग्रन्थेषु पक्षद्वयस्य समावेशः परिलक्ष्यते, किन्तु भौतिकदृष्टिप्रधानतया मानवः समाजोपयोगिनी व्यवस्थाम् एव संगृह्णाति। आध्यात्मिकसूक्तिपुञ्जम् अपि असौ सामाजिकव्यवस्थासन्दर्भे परिपश्यति, कथयति च। शास्त्रेषु इत्थं लिखितमस्ति। एतस्मात् कारणात् वेदव्यासः उभयार्थम् एक एव महाभारतग्रन्थं विलिखन् सन् अपि आध्यात्मिकक्रियायाः संकलनं गीतायाः रूपेण पृथक् कृतवान्, येन जनाः अस्मिन् कल्याणपथे भ्रान्तेः सम्मिश्रणं कर्तुं न शक्नुयुः। तैः आध्यात्मिकमूल्यैः सह प्रस्तुतमस्ति गीतायाः दिव्यसन्देशः। श्री परमात्मने नमः। यथार्थ गीता श्रीमद्भगवद्गीता अथ तृतीयोऽध्यायः। द्वितीये अध्याये भगवता श्रीकृष्णेनोक्तं यत् इयं बुद्धिः त्वदर्थं ज्ञानमार्गविषये प्रतिपादिता। कीदृशी बुद्धिः? इयमेव यत् त्वं युद्धं कुरु, जेष्यसि चेत् महामहिमस्थितेः प्राप्तिं करिष्यसि, पराजयिष्यसे चेत् तदापि देवत्वलाभः। विजये सर्वस्वमस्ति, पराजयेऽपि देवत्वमस्ति, किञ्चित् मिलत्येव। अतः अनया दृष्ट्या लाभे च हानौ च किञ्चित् प्राप्तिः भवत्येव, काचिदपि क्षतिः नास्ति। पुनः अकथयत्, साम्प्रतमिमामेव बुद्धिं त्वं निष्कामकर्मयोगविषये शृणु। यया बुद्ध्या युक्तो भूत्वा त्वं कर्मबन्धनात् सम्यक् मुक्तो भविष्यसि। पुनस्तस्याः विशेषतासु प्रकाशम् अकरोत्। कर्मविधानसमये परमावश्यकसावधानीनामुपरि बलं दत्तवान् योगीश्वरः। यत् फलस्य वासनायुक्तो मा भूः, कामनाविरहितः कर्मणि प्रवृत्तो भव। कर्मविधाने च तवा श्रद्धापि न स्यात्, येन त्वं कर्मबन्धनान्मुक्तो भविष्यसि। मुक्तस्तु भविष्यसि, किन्तु मार्गे स्वस्थितिर्न दृष्टिपथमायाता। अतः अर्जुन कृते निष्कामकर्मयोगापेक्षया ज्ञानपथः सरलः, प्राप्तियुतश्च प्रतीतः। स पप्रच्छ, जनार्दन, निष्कामकर्मयोगापेक्षया ज्ञानमार्गः भवतां दृष्टौ श्रेष्ठः अस्ति। तर्हि मां भयङ्करकर्मणि कथं नियोजयति? प्रश्नः स्वाभाविकः आसीत्। कल्प्यताम्, एकस्मिन् स्थाने गमनस्य द्वौ पन्थानौ वर्तेते। यदि भवता गन्तव्यमस्ति, तदा भवान् अवश्यं प्रश्नं करिष्यति यद् अनयोः कः सुगमः पन्थाः। यदि भवान् प्रश्नं न करोति, तर्हि नास्ति पथिकः भवान्।
यथावत् अर्जुनस्तथैव प्रश्नं कृतवान्। अर्जुन उवाच जायसी चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव। जनानामुपरि दया कर जनार्दन। यदि निष्काम कर्मयोगापेक्षया ज्ञानयोगः श्रेष्ठः इति भवतां मतम्, तर्हि हे केशव, भवान् मां भयंकरे कर्मयोगे किमर्थं नियोजयति? निष्काम कर्मयोगे अर्जुनेन भयंकरता समवलोकिता। कुतो हि अस्मिन् निष्काम कर्म विधाने तव अधिकारः अस्ति न च फलप्राप्तौ। कर्मविधौ अपि अश्रद्धा मा भवेत्। निरन्तरञ्च समर्पणेन सह योगोपरि दृष्टिं दधानः कर्मणि संलग्नो भव। यदा हि ज्ञानमार्गे पराजये सति देवत्वमस्ति, विजये सति महामहिमस्थितिः वर्तते। स्वलाभहानिं स्वयं पश्यन् अग्रे वर्धनमस्ति। अनया रीत्या निष्कामकर्मयोगापेक्षया अर्जुनाय ज्ञानमार्गः सरलः प्रतीतः। अत एव स निवेदितवान्, व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। भवान् उपर्युक्त वचनेन मम बुद्धिं मोहयति। वस्तुतस्तु भवान् मम बुद्धेः मोहं दूरयितुं प्रवृत्तः अभवत्। अतः अनयोः एकतरं मार्गं निश्चित्य माम् उपदिशतु, येन अहं श्रेयः परमकल्याणं मोक्षं प्राप्तं कर्तुं शक्नुयाम्। अतः परं कृष्ण उक्तवान्। श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन सांख्यानां कर्मयोगेन योगिनाम्। हे निष्पाप अर्जुन, अस्मिन् संसारे सत्यशोधनार्थं द्वे धारे यथा पूर्वं प्रतिपादिते स्तः। प्रथमायाः धारायाः तात्पर्यं कदाचित् सत्ययुगे त्रेतायां वा नहि, प्रत्युत इदानीं यां धारां द्वितीये अध्याये उक्तवानहम्। ज्ञानिनां कृते ज्ञानमार्गः, योगिनां कृते निष्कामकर्ममार्गः वर्णितः। उभयोः मार्गयोः अनुसारेण कर्म तु करणीयं भविष्यति। कर्म अनिवार्यमस्ति। न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यसनादेव सिद्धिं समधिगच्छति। अर्जुन, मनुष्यस्तु कर्मणाम् अनारम्भेण निष्कामकर्मतया अन्तिमां स्थितिं प्राप्नोति। न कृतारम्भक्रियायाश्च परित्यागमात्रेण भगवत्प्राप्तिरूपिणं परमसिद्धिमेव लभते। साम्प्रतं
तुभ्यं ज्ञानमार्गः रुचिकरः भवेत् अथवा निष्कामकर्ममार्गः, उभयोः कर्म करणीयं भवति। प्रायः अस्मिन् स्थले जनाः संक्षिप्तमार्गं सुरक्षाञ्च अन्वेष्टुम् आरभन्ते। कर्मारम्भ एव न कुर्वीत इत्थं निष्कर्मी भवेत्। क्वचित् एतादृशीं भ्रान्तिं नावशिष्येत्। अतएव श्रीकृष्णः सबलम् उपदिशति यत् कर्मणामनारम्भात् कोऽपि निष्कर्मभावं नासादयति। शुभाशुभकर्मणां यत्रान्तो वर्तते परमनिष्कर्मतायाः तां स्थितिं कर्मविधानेनैव प्राप्तुं शक्यते। अनेनैव प्रकारेण नैके जनाः कथयन्ति अहमस्मि ज्ञानमार्गी, ज्ञानमार्गे कर्मास्त्येव नहि। एवं मत्वा कर्मत्यक्तारः न भवन्ति ज्ञानिनः। कृतारम्भायाः क्रियायाः त्यागमात्रेण कोऽपि भगवत् साक्षात्काररूपीं परमसिद्धिं न प्राप्नोति। कुतो हि? न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत्, कार्यते ह्यवशः कर्म सर्वः प्रकृतिजैर्गुणैः। कोऽपि पुरुषः कस्मिन्नपि काले क्षणमपि कर्मविधानं विना न तिष्ठति। कुतो हि? सर्वे पुरुषाः प्रकृतिप्रसूतैः गुणैः विवशा भूत्वा कर्म कुर्वन्ति। प्रकृतिप्रसूता गुणाश्च यावत् जीवन्ति तावत् कोऽपि पुरुषः कर्मविधानं विना न स्थातुं शक्नोति। चतुर्थाध्यायस्य 33तमे 37तमे च श्लोके श्रीकृष्णः कथयति यत् सर्वाणि कर्माणि ज्ञानकुक्षौ विलीनानि भवन्ति। ज्ञानरूपाग्निः सकलानि कर्माणि भस्मसात् करोति। अत्र स कथयति यत् कर्मविधानं विना न कोऽपि वर्तते। अन्ततस्ते महापुरुषाः यत् कथयन्ति किं तेषामस्ति आशयः? यत् यज्ञं कुर्वन्तः त्रिगुणातीते जाते सति मनसो विलयेन साक्षात्कारेण स यज्ञस्य परिणामे प्राप्ते सति कर्माणि शेषाणि भवन्ति। तन्निर्धारितक्रियायाः पूर्णतातः पूर्वकर्माणि न विलीयन्ते। प्रकृतिः पिण्डं न मुञ्चति। कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचार स उच्यते। इति स्थितावपि विशेषरूपेण मूढजनाः ये कर्मेन्द्रियाणि हठपूर्वकं निरुध्य इन्द्रियाणां भोगान् मनसा स्मरन्तः सन्तः वर्तन्ते ते सन्ति मिथ्याचारिणः, पाखण्डिनः न तु ज्ञानिनः। प्रमाणितमस्ति यत् कृष्णस्य कालेपि एतादृश्यः रूढ्यः विद्यमाना आसन्। जनाः विधानार्हां क्रियां विधायेन्द्रियाणि हठबलेन अवरुद्ध्य तिष्ठन्ति स्म। कथयन्ति स्म च अहं ज्ञानी, अहं पूर्णः। किन्तु श्रीकृष्णः कथयति यत् इमे धूर्ताः सन्ति, ज्ञानमार्गं प्रियं लगेत् निष्कामकर्मयोगं वा। उभयोः मार्गयोः कर्म करणीयं भवति।
यस्त्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियैः कर्मयोगम् असक्तः स विशिष्यते। अर्जुन, यः पुरुषः मनसेन्द्रियाणि वशीकृत्य यदा मनस्यपि वासनानां स्फुरणं न भवेत् सर्वथा अनासक्तः सन् कर्मेन्द्रियैः कर्मयोगस्य आचरणं विदधाति स श्रेष्ठः अस्ति, साधु अस्ति। बोधः अभवत् यत् कर्माचरणं विधेयम्। किन्तु अयं प्रश्नः उत्तिष्ठति यत् कीदृशं कर्म विधेयम्? अत्र ब्रूते कृष्णः नियतं कुरु कर्म त्वं कर्मजायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः। अर्जुन, त्वं निर्धारितं कर्म कुरु। अर्थात् कर्माणि तु बहूनि सन्ति, तेष्वेकं किमपि चयनीतं कर्म अस्ति। तन्नियतं कर्म कुरु। कर्माविधानापेक्षया कर्मकरणमेव श्रेष्ठम् अस्ति। अतएव यत् कुर्वन् स्थास्यति अल्पामपि दूरीं पारयिष्यसि। तदा यथा पूर्वं कथितं यत् महान् जन्म मृत्योर्भयादुद्धारकः तेन श्रेष्ठः अस्ति। कर्मणः अकरणेन तव शरीरयात्रापि न भविष्यति सिद्धा। शरीरयात्रायाः अर्थं जनाः कुर्वन्ति शरीरनिर्वाहः। कीदृशः शरीरनिर्वाहः? किं भवान् शरीरम्? अयं पुरुषः जन्मजन्मान्तरतः युगयुगान्तरतः शरीरस्य यात्रां कुर्वन् समायाति। यथा वस्त्रं जीर्णं जातं तदा द्वितीयं तृतीयं वस्त्रं धारितम्। इत्थमेव कीटपतङ्गतः मानवावधिं यावत् ब्रह्मण आरभ्य यावन्मात्रं जगत् तत्सर्वं परिवर्तनशीलम् अस्ति। उच्चैः नीचैः योनिषु अनवरतम् अयं जीवः शरीराणाम् एव यात्रां कुर्वन् वर्तते। कर्म किम् अपि एतादृशं वस्तु वर्तते यदस्याः यात्रायाः सिद्धिं कुर्वीत पूरयेद्वा। मन्यताम् एकमेव जन्म ग्रहणमद्यापि प्रवर्तते। साम्प्रतन्तु पथिकश्चलन्नेवास्ति। स भिन्न शरीराणां यात्रां कुर्वन् वर्तते। यात्रा तु तदा पूर्णा भविष्यति यदा गन्तव्यं मिलेत्। परमात्मनि स्थितेः अनन्तरम् अस्यात्मनः शरीराणां यात्रा समाप्ता भवति। अर्थात् शरीरत्यागस्य शरीरधारणस्य च क्रमः समाप्तिं याति। अतः कर्म तादृशं किम् अपि अस्ति वस्तु यदस्य पुरुषस्य पुनः शरीरयात्रायाः आवश्यकता न भवेत्। मोक्षसे शुभात् अर्जुन, इदं कर्म कृत्वा त्वम् अशुभात् संसारबन्धनात् मुक्तो भविष्यसि। कर्म किमपि एकं तादृशं वस्तु अस्ति यत् संसारबन्धनात् मुक्तिं दापयति। साम्प्रतं प्रश्नः जागर्ति यत् तन्निर्धारितं कर्म किमस्ति। अतः परं कृष्णः कथयति, यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गः
समाचर। अर्जुन, यज्ञस्य प्रक्रियैव कर्मास्ति, ताः सर्वोपक्रिया अपि कर्मकोटिम् आरोहन्ति, याभिर्यज्ञं पूर्णतामेति। सिद्धमस्ति यत् कर्म एकं निर्धारित प्रक्रिया अस्ति, अतः अतिरिक्तं यानि कर्माणि भवन्ति, किन्तु एतानि कर्माणि नहि। कृष्णः कथयति, नहि ते कर्माणि न सन्ति, अन्यत्र लोकोऽयं कर्मबन्धनः। अस्य यज्ञस्य प्रक्रियातः व्यतिरिक्तं संसारे यत्किञ्च कर्म सम्पाद्यते, अखिलं जगत् यस्मिन्नहर्दिनं व्यस्तमस्ति, तदस्य लोकस्य एकबन्धनमस्ति, न तु कर्म। मोक्ष्यसे अशुभात्, अशुभादर्थात् संसारबन्धनात् मुक्तिदापयितृ अस्ति। मात्र यज्ञस्य प्रक्रियैव कर्म अस्ति, तदुपक्रिया समूहः अपि कर्म अस्ति, येन यज्ञः पूर्यते। अत अर्जुन, तस्य यज्ञस्य पूर्तये संगदोषात् पृथग्भूय सम्यग् रूपेण कर्माचरणं कुरु। संगदोषात् पार्थक्यं विनेदं कर्म न सिद्ध्यति। साम्प्रतम् अहम् अवगच्छम् यत् यज्ञस्य प्रक्रियैव कर्म अस्ति, किन्तु अत्रैको नवीनो प्रश्नः समुत्पन्नो भवत् यत् तद्यज्ञं किमस्ति यं विदधीत्। एतदर्थं प्रथमं यज्ञस्य रहस्यं नोक्त्वा श्रीकृष्णः वदति यत् यज्ञस्यागमनं कुतः, अयं ददाति किम्। तस्य विशेषतासु प्रकाशं प्रसार्य चतुर्थे अध्याये च विवेचितं यत् यज्ञः किमस्ति। यमहं कार्यरूपे परिणतं कुर्याम्, तथा च मया यत् कर्म सम्पाद्येत। योगेश्वर श्रीकृष्णस्य रहस्य विस्फोटन शैल्या सुस्पष्टं प्रतीयते यत् कृष्णः यस्य वस्तुनः चित्रणं कर्तुं कामयते, प्रथमं तु तस्य वस्तुनः विशेषतां चित्रयति, येन श्रद्धा जागृता भवेत्। तत्पश्चात् कृष्णः तस्मिन् व्यवह्रियमाणान् सावधानी प्रकारान् वर्णयति। अन्ततः मुख्यसिद्धान्तं प्रत्यपादयत्। स्मरणीयमेतत् यत् श्रीकृष्णः अत्र कर्मणः द्वितीयाङ्गस्योपरि प्रकाशं प्रसारितवान् यत् कर्म एका निर्धारिता क्रियास्ति। यत् किञ्चित् क्रियते जनैः तत्सर्वं कर्म न अस्ति। द्वितीये अध्याये प्रथमवारं कर्म नाम गृहीतम्, तस्य विशेषतासु च बलम् अददात्। तत्र करणीय सावधानीनामुपरि प्रकाशम् अकरोत्, किन्तु नैतदुक्तं कृष्णेन किमस्ति कर्म। अत्र तृतीयेऽध्याये कथयति यत् कर्मविधानं विना न कश्चित् तिष्ठति। प्रकृतिपराधीनो भूत्वा मनुष्यः कर्म करोति। अतः परं ये जनाः हठबलेन इन्द्रियाणि रुन्धन्ति, मनसा विषयाणां चिन्तनं कुर्वन्ति, ते सर्वे दम्भिनः दम्भाचारिणश्च सन्ति। अत एव अर्जुन, मनसेन्द्रियाणि समाहृत्य त्वं कर्म कुरु। किन्तु प्रश्नः यथावत् यत् कीदृशं कर्म करवाणि। इत उपरि योगेश्वरः श्रीकृष्णः कथितवान्, अर्जुन त्वं निर्धारितं कर्म कुरु। साम्प्रतं प्रश्न उदेति यत् किं नाम निर्धारित कर्म। यदहं करवाणि तदोक्तं कृष्णेन यत् यज्ञस्य कार्यरूपे विपरिणमनं कर्म अस्ति। पुनरुत्तिष्ठति प्रश्नः, यज्ञः किमस्ति। अत्र यज्ञस्योत्पत्तिं विशेषताञ्च वर्णयित्वा
शांतो भविष्यति वक्ता। अग्रिमे चतुर्थाध्याये यज्ञस्य पूर्णरूपं मेलिष्यति। यस्य विधानमेव कर्म अस्ति। कर्मणा इयं परिभाषा गीतावबोधस्य कुञ्जिका अस्ति। संसारे जनाः यज्ञातिरिक्तं किमपि कर्म कुर्वाणा वर्तन्ते। कश्चित् कृषिं करोति, कश्चित् व्यापारं करोति, कश्चित् पदासीनः शास्ति, कश्चित् तु सेवते, कश्चित् आत्मानं बुद्धिजीवीति भाषते, कश्चित् तु श्रमजीवी, कश्चित् तु समाजसेवां कर्म मनुते, कश्चित् तु देशसेवां। येषु कर्मसु च जनाः सकामनिष्कामयोः च कर्मणः पीठिकां कल्पयन्ति। किन्तु श्रीकृष्णः कथयति न इमानि कर्माणि। अन्यत्र लोकोऽयं कर्मबन्धनः। यज्ञप्रक्रियातिरिक्तं यत्किञ्चित् कर्म क्रियते तदस्य लोकस्य बन्धनकारकं कर्म अस्ति, न तु मोक्षदं कर्म। वस्तुतः यज्ञस्य प्रक्रिया एव कर्म अस्ति। साम्प्रतं यज्ञं न व्याख्याय पूर्वमेतत् प्रकाशयति यत् यज्ञः कुतः समायातः। सह यज्ञाः प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यध्वम् ईशवोस्त्विष्टकामधुक्। प्रजापतिः ब्रह्मा कल्पादौ यज्ञेन सह प्रजाः विरच्य उक्तवान् यदस्य यज्ञद्वारेण वृद्धिम् आप्नुहि। अयं यज्ञः युष्मभ्यम् इष्टकामधुक्, यस्मिन् कदापि अनिष्टः मा भवेत्। विनाशरहितेष्टसम्बद्धकामानां पूर्तिकरो भवेत्। यज्ञसहितं प्रजाः कः अरचयत्? प्रजापतिर्ब्रह्मा। ब्रह्मा कः? किं चतुर्मुख अष्टनेत्रश्च देवः यथा प्रचारः अस्ति? नहि। कृष्णानुसारेण देवता नाम्नी कापि सत्ता न वर्तते। पुनः प्रजापतिः कः? वस्तुतः यः प्रजानां मूलोद्गमस्थाने परमात्मनि प्रवेशं प्राप्तवान् स महापुरुषः प्रजापतिः अस्ति। बुद्धिरेव ब्रह्मास्ति। अहंकार शिव बुद्धि अज मन शशि चित्त महान् इति रामचरितमानस। तस्मिन् समये बुद्धिः यन्त्रमात्रं भवति। तस्य पुरुषस्य वाणी परमात्मैव वदति। भजनस्य वास्तविकक्रियायाः प्रारम्भानन्तरं बुद्धेः उत्तरोत्तरम् उत्थानं भवति। आरम्भे सा बुद्धिः ब्रह्मविद्या संयुक्ता भवनेन ब्रह्मविद् कथ्यते। क्रमशः विकाराणां शमनानन्तरं ब्रह्मविद्यायां श्रेष्ठत्वादयं ब्रह्मविद् वरः समुच्यते। उत्थानोत्तरं सूक्ष्मता प्राप्ते सति बुद्धेः अवस्था विकसिता भवति। सा ब्रह्मविद् वरीयान् उदीर्यते। तस्याम् अवस्थायां ब्रह्मवेत्तारः पुरुषाः अपरान् अप्युत्थानमार्गम् आनेतुम् अधिकारं प्राप्नुवन्ति। बुद्धेः पराकाष्ठास्ति ब्रह्मविद् वरिष्ठः, अर्थात् ब्रह्मविदः सावस्था यस्याम् इष्टः प्रवहति। एवं स्थितिवन्तः महापुरुषाः प्रजानां मूलोद्गमे परमात्मनि प्रविष्टाः स्थिताश्च वसन्ति। एतेषां महापुरुषाणां बुद्धिः मात्र यन्त्रम् अस्ति। स एव प्रजापतिः कथ्यते। स प्रकृतेः द्वन्द्वस्य विश्लेषणं कृत्वा आराधनाक्रियायाः रचनां करोति।
यज्ञानुरूपसंस्काराणां प्रदानमेव प्रजायाः रचनास्ति। इतः पूर्वं समाजः अचेतावस्थायां तिष्ठति। सृष्टिः अनादिः अस्ति। संस्काराः पूर्वत एव सन्ति, किन्तु अस्तव्यस्तविकृताः वर्तन्ते। यज्ञानुरूपं तेषां रचनैव सुसज्जीकरणम् अस्ति। एवन्दृशः पुरुषः कल्पादौ यज्ञसहितं प्रजां व्यरचयत्। कल्पनिरोगं वर्तयति। वैद्यः कल्पं करोति, कश्चित् कायाकल्पं करोति। अयं क्षणिकः शारीरिकः कायाकल्पः अस्ति। वास्तविकः कल्पस्तु तदा भवति यदा भवरोगान्मुक्तिर्मिलति। आराधनायाः प्रारम्भः अस्य कल्पस्य पूर्वपीठिका अस्ति। आराधना पूरिता भवत् तदा भवतः कल्पोऽपि पूरितः। अनेन प्रकारेण परमात्मस्वरूपस्थमहापुरुषाः भजनस्यारम्भे यज्ञसहितान् संस्कारान् सुगठितं कृत्वा कथितवन्तः यद् अनेन यज्ञेन त्वं वृद्धिं प्राप्स्यसि। कीदृशी वृद्धिः? किं मृद्निर्मितं भवनं परिपक्वेष्टिका भवनं भविष्यति? आयस्रोतांसि वर्धिष्यन्ते? नहि। यज्ञ इष्टकामधुक् नाम इष्टसम्बद्धानां कामनानां पूर्तिः करिष्यति। इष्टोऽसि परमात्मा, तस्य परमात्मनः सम्बद्धकामना पूर्तिकरोऽस्ति। प्रश्नः स्वाभाविकोऽस्ति यत् यज्ञः साक्षात् परमात्मप्राप्तिं कारयिष्यति अथवा क्रमानुसारेण शनैः शनैः। देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यथ। अस्य यज्ञस्य माध्यमेन देवानां समुन्नयनं विधेयम्, अर्थात् दैवी सम्पदः वृद्धिं विधेहि। ते देवाः युष्माकम् उन्नयनं करिष्यन्ति। अनेन प्रकारेण परस्परं वृद्धिं कुर्वन् परमश्रेयः प्राप्स्यसि। यदनु किमपि प्राप्तव्यः शेषो न भविष्यति। एतादृशं परमकल्याणं लभस्व। यथा यथा यज्ञे प्रवेशं करिष्याम्यहं तथा तथा हृदयदेशे दैवीं सम्पदर्जिता सती स्थास्यति। अग्रे यज्ञस्य अर्थः भविष्यति आराधना विधिः। परमदेवः एकमात्रं परमात्मा अस्ति। तस्मिन् परमात्मनि प्रवेशदापयित्री या सम्पद् वर्तते, अन्तःकरणस्य या सजातीयाः प्रवृत्तिरस्ति, तामेव दैवी सम्पद् इति कथयन्ति सिद्धाः। सा परमदेवं प्रापयति, अतएव सा दैवी सम्पद् कथ्यते। न तु बाह्यदेवता प्रस्तरसलिलानि यथा जनाः कल्पनां कुर्वन्ति। योगेश्वर श्रीकृष्णस्य वक्तव्येषु तेषां न किमपि अस्तित्वम्। अग्रे वदति योगेश्वरः, इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविताः तैर्दत्तानप्रदायैभ्यो यो भुङ्क्तेस्तेन एव सः। यज्ञद्वारेण संवर्धिताः देवताः नाम दैवी सम्पत् भवते इष्टान् भोगान् हि दास्यन्ते। इष्टं
अर्थात आराध्य संबद्ध भोगान दास्यन्ते नान्यत् किमपि तैः दत्तान् नाम त एवैकमात्रं दातारः इष्टस्य प्राप्तेः नान्यः कोऽपि अपरः विकल्पः। एतेषां दैवीगुणानां संवर्धनं विना ये जनाः अस्याः स्थितेः भोगरूपलाभं लभन्ते ते निश्चयरूपेण चौराः सन्ति। यदासौ प्राप्तवान् एव नहि तर्हि भोक्ष्यसे किम्? किन्तु कथयति अवश्यम् एवं यद् अहं पूर्णोऽस्मि तत्त्वदर्शी चास्मि एवं निराधारां घोषणां कर्ता अस्मात् पथः मुखस्य तिरोहयिता स निश्चयेन चौरः न तु प्राप्तिकर्ता। किन्तु प्राप्तिकर्तारः किं लभन्ते? यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते त्वघं पापा ये पचन्त्यात्मकारणात्। यज्ञावशिष्टमन्नं भोक्तारः साधुजनाः सर्वेभ्यः पापेभ्यः मुक्ताः भवन्ति। दैवी संपदः वृद्धिं कुर्वन् कुर्वन् परिणामे प्राप्तकाल एव पूर्तिकालोऽस्ति। यदा यज्ञः सम्पन्नः तदावशिष्टं ब्रह्म एव अन्नम् अस्ति। अमुमेव विषयं श्रीकृष्णः प्रकारान्तरेण उक्तवान्। यज्ञशिष्टामृतभुजो यान्ति ब्रह्म सनातनम्। यज्ञः यं सृजति तम् अशनम् आस्वादयन् ब्रह्मणि प्रविष्टो भवति। अत्र योगेश्वरः कथयति यत् यज्ञावशिष्टाशनं नाम ब्रह्मपीयूषं पानकर्तारः जनाः सर्वेभ्यः पापेभ्यो मुक्तिं लभन्ते। सन्तजनास्तु मुक्ता भवन्ति, किन्तु पापी जनाः मोहस्य माध्यमेन उत्पत्स्यमान शरीरस्य हेतवे स्वयं पाच्यन्ते। ते पापं खादन्ति। ते भजनमपि कृतवन्तः, आराधनामपि ज्ञातवन्तः, अग्रेसरा अपि बभूवुः, किन्तु विनिमये एका मधुरा कामना प्रादुर्भूता यत् आत्मकारणात् नाम शरीराय शरीरस्य च सम्बन्धम् अधिकृत्य किञ्चित् उपलभ्येत। तस्मै तु मेलिष्यति, किन्तु तावत् भोगानन्तरं स आत्मानं तत्रैव स्थिरं प्राप्स्यति। यतो गमनारम्भः कृतः इतोऽधिका हानिः का भविष्यति? यत् इदं शरीरं नश्वरं तर्हि अस्य सुखभोगाः कियत्कालं यावत् सहयोगं करिष्यन्ति? आराधनां तु ते कुर्वन्ति, किन्तु विनिमये पापं भुञ्जन्ति। पलटी सुधा ते सठ विशलेहि। स तु नश्यति नहि, किन्तु अग्रे न वर्धिष्यते। अतएव श्रीकृष्णः निष्कामभावेन कर्म नाम भजनं विधातुं प्रेरयति। इदानीं यावत् श्रीकृष्णः सन्दिष्टवान् यत् यज्ञः परमश्रेयः ददाति, तस्य च रचना महापुरुषाणां माध्यमेन भवति। किन्तु महापुरुषाः प्रजायाः रचनायां किमर्थं प्रवृत्ताः भवन्ति? अत्र कृष्णः कथयति, अन्नाद्भवन्ति भूतानि पर्जन्यादन्नसम्भवः यज्ञाद्भवति पर्जन्यो यज्ञः कर्म समुद्भवः।
कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवम् तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। सर्वप्राणिनः अन्नात् प्रादुर्भवन्ति। अन्नं ब्रह्मेति व्यजानात् नाम अन्नं परमात्मा एव अस्ति। तं ब्रह्म पीयूषमभिलक्ष्य प्राणी यज्ञोन्मुखमग्रेसरो भवति। अन्नस्य प्रादुर्भावः वृष्ट्या भवति। मेघमण्डलद्वारेण सम्भवा वर्षा न हि अपितु कृपावृष्टिः। पूर्वं सञ्चितं यज्ञकर्म एव कृपारूपेण वर्षति। अद्यतनाराधनश्च कृपारूपेण मेलिष्यति। एतदेव वृष्टिर्यज्ञात् भवति। स्वाहापदस्य उच्चारणेन तिलयवादीनां दाहेन वृष्टिः चेत् सुसम्भवा तदा विश्वस्य अधिकांशतः मरुभूमयः कथम् ऊषरत्वं लभन्ते, उर्वराः कथं न स्युः। अत्र कृपावृष्टिः यज्ञानुदानम् अस्ति। अयं यज्ञः कर्मभिः उत्पन्नः अस्ति। कर्मभिः एव यज्ञः पूर्णतामेति। तत्कर्म वेदादुत्पन्नं जानीहि। वेदः ब्रह्मस्थितमहापुरुषाणां वागस्ति। यत् तत्त्वं विदितं नास्ति तस्य प्रत्यक्षानुभूतेर्नाम वेदः अस्ति, न तु केषाञ्चित् श्लोकानां सङ्ग्रहः। वेदा अविनाशिनः परमात्मनः समुत्पन्नान् जानीहि। उक्तं तु महात्मभिः, किन्तु ते परमात्मनि तद्रूपा बभूवुः। तेषां माध्यमेन अविनाशी परमात्मा एव व्याहरति। अतएव वेदाः अपौरुषेयाः समुच्यन्ते। महापुरुषाः वेदान् कुतः प्रापुः? वेदस्तु अविनाशिनः परमात्मनः प्रादुर्भूतः। ते महापुरुषाः परमात्मनः स्वरूपाः। ते मात्र यन्त्राणि सन्ति। अतएव तेषां द्वारा स वदति। कुतो हि यज्ञद्वारेणैव मनसः निरोधकाले स विदितो भवति। एतेन सर्वव्यापी परमाक्षरः परमात्मा सर्वदा यज्ञे प्रतिष्ठितोऽस्ति। यज्ञ एव परमात्मानं प्राप्तुम् एकमात्रम् उपायः अस्ति। अस्मिन् विषये पुनः प्रेरयति। एवं प्रवर्तितं चक्रं नानुवर्तयति हयः अघायुरिन्द्रियारामो मोघं पार्थ सजीवति। हे पार्थ, ये पुरुषाः अस्मिन् लोके मानवशरीरं प्राप्य उक्तप्रकारेण वर्णितसाधनचक्रानुसारेण न हि प्रवर्तन्ते, अर्थात् दैवी सम्पद्, उत्कर्षविधानं, देवतानां संवर्धनं, परस्परं वृद्धिक्रियामाध्यमेन अक्षयधामस्य प्राप्तिकरणम्, अस्य क्रमस्यानुसारेण यः न आचरणं करोति, इन्द्रियाणां सुखम् आदातुमिच्छन् पापायुः पुरुषः व्यर्थमेव जीवति। अयि बन्धुजनाः, योगेश्वरः श्रीकृष्णः द्वितीयेऽध्याये कर्म नाम जग्राह। अस्मिन् अध्याये च उक्तवान् यत् नियतकर्मणः आचरणं कुरु। यज्ञस्य प्रक्रिया एव कर्म अस्ति। एतदतिरिक्तं यत् किञ्चित् कर्म क्रियते तदस्य लोकस्य बन्धनम् अस्ति। अतएव सङ्गदोषात् पृथग्भूय तस्य यज्ञस्य पूर्तये कर्मणः आचरणं कुरु। योगेश्वरः कृष्णः
यज्ञस्य विशेषतासु प्रकाशं कृतवान् उक्तवान् च यज्ञस्योत्पत्तिः ब्रह्मणः अस्ति। प्रजाः अन्नमुद्दिश्य तस्मिन् यज्ञे प्रवृत्ताः भवन्ति। यज्ञः कर्मणः कर्म च अपौरुषेय वेदात् उत्पद्यते। यदा हि वेदमन्त्राणां द्रष्टारः महापुरुषाः आसन् येषां पुरुषत्वं तिरोहितम् अभूत्। प्राप्त्या सः अविनाशी परमात्मा एव शेषः अभवत्। अतएव वेदाः परमात्मनः उत्पन्नाः सन्ति। सर्वव्यापी परमात्मा यज्ञे सर्वदा प्रतिष्ठते। अस्य साधनचक्रानुसारेण यो न हि व्यवहरति स पापायुः पुरुषः इन्द्रियसुखस्य इच्छुकः अस्ति, स व्यर्थं जीवति। अर्थात् यज्ञ एतादृशविधिविशेषः अस्ति यस्मिन् इन्द्रियाणि सुखं न लभन्ते, अपितु अक्षयसुखस्य लाभः मिलति। इन्द्रियाणां संयमेन साकं यज्ञे प्रवर्तितुं विधानमस्ति। इन्द्रियाणां सुखं वाञ्छतः जनाः पापायुषः सन्ति। इदानीं यावत् श्रीकृष्णः नैतद् उपदिष्टवान् यत् यज्ञः किम् अस्ति, किं तावत् यज्ञविधानं कुर्वन्तः एव स्थास्यामो अथवा अस्य कदाचित् अन्तः भविष्यति। अत उपरि योगेश्वरः ब्रूते यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते। परन्तु यो मनुष्यः आत्मनि रतः आत्मतृप्तः आत्मसन्तुष्टश्चास्ति तस्य कृते किमपि कर्तव्यं नावशिष्यते। एतदेव लक्ष्यमासीत्। यदा अव्यक्तः सनातनः अविनाशी आत्मतत्त्वं प्राप्तोऽभवत् तदा अग्रे कम् अन्वेषयामि। एतादृशस्य पुरुषस्य कृते न कर्मणः आवश्यकता वर्तते, न कस्य अपि आराधनायाः। आत्मपरमात्मानौ परस्परं पर्यायवाचिनौ स्तः। अस्यैव पुनश्चित्रणं करोति नैव तस्य कृतेनार्थो नाकृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः। अस्मिन् संसारे तेन पुरुषेण क्रियमाण कर्मणा न कोऽपि लाभः, कर्मत्यागेन च न काचिद् हानिः। यदा हि पूर्वम् आवश्यकम् आसीत् तस्य सर्वेषु प्राणिषु कश्चिदपि स्वार्थः न शेषो भवति। आत्मैव तु शाश्वतः सनातनः अव्यक्तः अपरिवर्तनशीलः अक्षयश्चास्ति। यदा स एव प्राप्तः तेनैव सन्तुष्टः तेनैव तृप्तः तस्मिन्नेव ओतप्रोतः स्थितश्चास्ति। अपरा कापि सत्ता न विद्यते। तदा कस्यान्वेषणं करवाणि? प्राप्स्यति किम्? तस्य पुरुषस्य कृते कर्मत्यागेन अपि न कापि हानिः। कुतो हि विकाराः यस्मिन् चित्ते अंकिताः भवन्ति तच्चित्तम् एव अनावशिष्टम्। तस्य सम्पूर्ण जीवेषु बाह्यजगति आन्तरिकसङ्कल्पेषु च न लेशमात्रमपि किमपि प्रयोजनम् अवशिष्यते। सर्वाधिकं प्रयोजनं तु परमात्मप्राप्तिः एव आसीत्। यदा स उपलब्धः तदा अपरेण तस्य किं प्रयोजनम्?
तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः। इमां स्थितिं प्राप्तुं त्वम् अनासक्तः सन् निरन्तरं कार्यं कर्म नाम करणीयं यत् कर्म तत् कर्म एव सम्यग् रूपेण सम्पादय। कुतो हि अनासक्तः पुरुषः कर्माचरणेन एव परमात्मानं प्राप्नोति। नियतं कर्म कार्यं कर्म एकमेवास्ति। कर्मणः प्रेरणां ददानः कथयति कृष्णः। कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः लोकसंग्रहमेवापि सम्पश्यन् कर्तुमर्हसि। जनकस्यार्थः राजा जनकः नहि, जन्मदाता जनकः समुच्यते। योग एव जनकः अस्ति। भवतः स्वरूपं जनयति प्रकटयति। योगेन युक्तः प्रत्येकं महापुरुषः जनकः अस्ति। एतादृशाः योगसंयुक्ताः बहवः ऋषयः जनकादयः। जनकादि ज्ञानिनः पुरुषाः अपि कर्मणा एव हि संसिद्धिं नाम कर्मद्वारैव परमसिद्धिं प्राप्नुयुः। परमसिद्धेः तात्पर्यं परमतत्त्वं परमात्मनः प्राप्तिः। जनकादयः यावन्तः पूर्ववर्तिनः ऋषयः प्रादुरभवन् अस्य कार्यं कर्मद्वारेण या यज्ञस्य प्रक्रिया अस्ति तत् कृत्वैव संसिद्धिं नाम परमसिद्धिं प्राप्तवन्तः। किन्तु प्राप्तेः अनन्तरं महापुरुषाः लोकसंग्रहं समीक्ष्य कर्म कुर्वन्ति। लोकहितं वाञ्छतः कर्म कुर्वन्ति। अतः त्वमपि प्राप्त्यनन्तरं लोकनायकत्वं प्राप्तुं कर्मविधानाय योग्यः असि। कथम्? इतः पूर्वम् अधुनैव श्रीकृष्णेनोद्घोषितं यत् प्राप्तेः अनन्तरं महापुरुषाः चेत् कर्म कुर्वन्ति तेन कर्मणा न च लाभः न च हानिः। पुनरपि लोकसंग्रहः नाम लोकहितव्यवस्थार्थं सम्यग् रूपेण नियतकर्मणः कुर्वन्ति आचरणम्। यद्यदाचरति श्रेष्ठः तत्तदेवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते। श्रेष्ठ पुरुषाः यद् यत् आचरणं कुर्वन्ति तदनुसारेण अपरे जनाः अपि समाचरन्ति। स महापुरुषः प्रमाणरूपेण यत् प्रस्तौति निखिलं जगत् तस्यानुकरणं करोति। पूर्वन्तु श्रीकृष्णः स्वरूपे स्थितस्य आत्मतृप्तस्य महापुरुषस्य दिनचर्योपरि प्रकाशमकरोत्। यन्महापुरुषाणां कर्मविधानेन न कोऽपि लाभः, कर्मत्यागेन न कापि क्षतिः। पुनरपि जनकादयः कर्मणि सम्यक् प्रकारेण रताः स्युः। तत्रैव तैः महापुरुषैः सह श्रीकृष्णः स्वं तुलयति, प्रमाणयति च यत् अहमपि महापुरुषः अस्मि एकः। न मे पार्थास्ति कर्तव्यम् त्रिषु लोकेषु किञ्चन
नानवाप्तमवाप्तव्यम् वर्त एव च कर्मणि। हे अर्जुन, मम द्वारा करणीयं कार्यं त्रिषु लोकेषु न विद्यते। इतः पूर्वं कथितं कृष्णेन, तेषु महापुरुषेषु न किमपि कर्तव्यं शेषायते। अत्र कथयति कृष्णः, त्रिषु लोकेषु मम द्वारा करणीयं किमपि कार्यं न अवशिष्टं, तथा किञ्चिन्मात्रमपि प्राप्तव्यं वस्तु सुदुर्लभं नास्ति। तदा अपि सम्यक् प्रकारेण कर्मणि वर्ते। किमर्थम्? यदि ह्यहं न वर्तेयम् जातु कर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। कुतो हि चेत् ससावधानः कदाचित् कर्मणि नाहं वर्ते, तदा सर्वसमाजः ममानुकरणं कृत्वा कर्मविरतः भविष्यति। किं भवताम् अनुकरणम् असमीचीनम्? कथयति कृष्णः, आम्। उत्सीदेयुरिमे लोका न कुर्यां कर्म चेदहम् संकरस्य च कर्ता स्याम् उपहन्यामि माः प्रजाः। यद्यहं ससावधानं कर्म न करवाणि तदायं सम्पूर्णो लोको भ्रष्टतां प्राप्नुयात्। अहञ्च संकरस्य वर्णसंकरस्य प्रवर्तको भवन् सन् समस्त प्रजायाः प्रध्वंसकः विनाशकश्च भवेयम्। स्वरूपे स्थिता महापुरुषाः चेत् सतर्कम् आराधनाक्रमे संलग्नाः न भवेयुः, तर्हि समाजः तस्यानुकरणं कृत्वा परिभ्रष्टः भविष्यति। महापुरुषस्तु कृताराधनः नैष्कर्म्यस्थितिं प्राप्तवान्। ते कर्म न कुर्युः, तदा तेषां कृते न कापि हानिः। किन्तु समाजस्तु साम्प्रतं यावत् आराधनायाः प्रारम्भम् एव न कुर्यात्। पृष्ठानुवर्तिनां मार्गदर्शनार्थं महापुरुषाः कर्म कुर्वन्ति। अहमपि करोमि, अर्थात् श्रीकृष्णः एकः महापुरुषः आसीत्, न तु वैकुण्ठाद् अवतरितः कश्चित् विशिष्टो भगवान्। स उक्तवान् यत् महापुरुषः लोकसंग्रहार्थं कर्म करोति। अहमपि करोमि। यदि न करवाणि तदा लोकस्य पतनं भविष्यति। सर्वे कर्मत्यागं करिष्यन्ति। अतीव चञ्चलं मनः। इदं सर्वं समीहते, केवलं भजनं नेच्छति। यदि स्वरूपस्थाः महापुरुषाः कर्म न कुर्युः, तदा अनुकरणविधिना पृष्ठानुवर्तिनः त्वरितं कर्मत्यागं करिष्यन्ति। व्याजबुद्ध्या ते जानीयुः यद् इमे भजनं न कुर्वन्ति, ताम्बूलं चर्वन्ति, परिमलं घर्षन्ति, सामान्यरूपेण वार्तालापं कुर्वन्ति, पुनरपि महापुरुषरूपेण मान्यतां लभन्ते। इत्थं चिन्तयित्वा ते समाराधनातः पराङ्मुखाः भवन्ति, पतन्ति च। श्रीकृष्णः कथयति, यद्यहं कर्म न कुर्यां तदा सर्वे भ्रष्टाः भविष्यन्ति। अहमपि वर्णसंकरस्य कर्ता भवेयम्। नारीणां दूषिते वर्णसंकरता तु दृष्टिपथायते, श्रुतिपथायते च। अर्जुनः अपि अस्मात् भयात् बहुविकलः आसीत्। यत् स्त्रियः दूषिताः भविष्यन्ति, तदा वर्णसंकराः सन्ततयः प्रादुर्भविष्यन्ति। किन्तु श्रीकृष्णः कथयति, यदि अहं
सावधानपूर्वकम् आराधनायां संलग्नः न भवामि तदा वर्णसंकरस्य कर्ता स्याम्। वस्तुतस्तु आत्मनः वर्णः शुद्धः अस्ति। परमात्मा स्वशाश्वतस्वरूपपथात् भ्रान्तता वर्णसंकरता अस्ति। यदि स्वरूपस्थः महापुरुषः क्रियायां न प्रवर्तते तदा जनाः तेषाम् अनुकरणे क्रियारहिताः भविष्यन्ति, आत्मपथः विचलिताः भविष्यन्ति, ते प्रकृतौ लुप्ताः भविष्यन्ति। नारीणां सतित्वस्य एवं विशेषजातिवर्गस्य शरीरस्य शुद्धता एका सामाजिकी व्यवस्था अस्ति। अधिकाराणां प्रश्न उदेति समाजस्य कृते तस्य उपयोगिता अपि वर्तते, किन्तु मातृपितृश्च विस्मृतेः सन्तानस्य साधनोपरि न कोऽपि प्रभावः समापतति। आपनकरनी पार उतरनी। हनुमान्, व्यासः, वसिष्ठः, नारदः, शुकदेवः, कबीरः, ईसा इत्यादि श्रेष्ठ महापुरुषाः बभूवुः। यदा हि सामाजिककुलीनतया तेषां सम्बन्धः नास्ति। आत्मा स्वकीयपूर्वजन्मनः गुणधर्मौ समादाय गच्छति। श्रीकृष्णः कथयति, मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति। मनसा संयुक्तेन्द्रियद्वारेण यत् कार्यम् अस्मिन् जन्मनि निष्पद्यते पूर्वतनसंस्कारम् आदाय जीवात्मा प्राचीनानि शरीराणि संत्यज्य नूतने शरीरे प्रविशति। अस्मिन् सन्दर्भे जन्मदातुर्मातुः पितुः किं च दायित्वम्? तेषां विकासे न कोऽप्यन्तरालो दृश्यते। अतो हि नारीणां दूषिते सति वर्णसंकरता न समायाति। नारीणां दूषणतया वर्णसंकरस्य न कोऽपि सम्बन्धः। शुद्धस्वरूपम् अभिलक्ष्य अग्रसरो न भूत्वा प्रकृतौ एव भ्रमणं वर्णसंकरः अस्ति। यदि महापुरुषाः सावधानतया क्रियासु नाम नियतकर्मणि प्रवर्तमानाः भवन्तः क्रियां न कारयेयुः तदा ते समस्तप्रजासमूहस्य हननकर्तारः घातकाश्च भवेयुः। साधनाक्रमे चलित्वा तस्य मूलाविनाशिनः प्राप्तिः एव जीवनमस्ति। प्रकृतौ च लक्षच्युतभ्रमणम् एव मृत्युः अस्ति। किन्तु स महापुरुषः इमां सकलां प्रजां चेत् क्रियापथे न चालयति, सकलां प्रजां पथच्युतितः सन्निवार्य सन्मार्गोपरि न चालयति, तदा असौ समस्तप्रजायाः हत्याकर्ता अस्ति, हिंसकः अस्ति। क्रमश्चलतः यश्चालयति स शुद्धाहिंसको भवति। गीतानुसारेण शरीरस्य निधनं नश्वरकलेवरस्य निधनं मात्र परिवर्तनम् अस्ति, न तु हिंसा। सक्ताः कर्मण्यविद्वांसो यथा कुर्वन्ति भारत, कुर्याद्विद्वांस्तथा सक्तः चिकीर्षुर्लोकसंग्रहम्। हे भारत, कर्मणि असक्ताः अज्ञानी जनाः यथा कर्म कुर्वन्ति तथैव कर्मणि अनासक्ताः विद्वांसः पूर्णज्ञातारः अपि लोकहृदये प्रेरणां
कल्याणसंग्रहञ्च वाञ्छतः कर्म कुर्युः। यज्ञस्य विधिं जानानः कुर्वन्तश्चापि वयम् अज्ञानिनः। ज्ञानस्य अर्थः अस्ति प्रत्यक्षम् अवबोधः। यावल्लेशमात्रमपि मम पृथक्ता वर्तते तावत् आराध्यः अपि पृथगेव। तदानीं यावत् अज्ञानस्य विद्यमानता, यावत् अज्ञानमस्ति तावत् कर्मणि आसक्तिः अवतिष्ठते। अज्ञानी जनः यावत् असक्त्याराधनां करोति तथैव अनासक्तोऽपि। यस्य कर्मणा प्रयोजनम् अस्ति एव न, तदासक्तिः कथं भविष्यति? एतादृशः पूर्णज्ञः महापुरुषः अपि लोकहिताय कर्म कुर्यात्, दैवीसम्पदः उत्कर्षं विदधीत, यथा समाजः तम् अनुसरेत्। न बुद्धिभेदं जनयेद् अज्ञानां कर्मसङ्गिनां, जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन्। ज्ञानी पुरुषाणां कर्तव्यमस्ति यत्ते कर्मणि आसक्तानाम् अज्ञानी जनानां बुद्धौ भ्रमं न उत्पादयेयुः। अर्थात् स्वरूपस्थाः महापुरुषाः ध्यानं दद्युः यत् तेषां केनाप्याचरणेन पृष्ठानुवर्तिनां जनानां मनसि कर्म प्रति अश्रद्धा नोत्पद्येत्। परमात्मतत्त्वयुक्तस्य महापुरुषस्य कर्तव्यमस्ति यत् स्वयं सम्यग्रूपेण नियतं कर्म कुर्वन् तैरपि कर्म कारयेयुः। इदमेवासीत् कारणं यत् पूज्य महाराजाः वृद्धावस्थायामपि रात्रौ 2 वादने उत्थाय कांसितुम् आरभत। 3 वादनतः वदितुं प्रारभन्ते स्म। उत्तिष्ठत मृत्तिकापुत्तलाः सर्वे समुत्थाय चिन्तने लगन्ति स्म। तदा तु स्वयं किञ्चित् कालाय शयनं कुर्वन्ति स्म। कियत्कालानन्तरं पुनरुत्थाय तिष्ठन्ति स्म, कथयन्ति स्म, यूयं विचारयथ यन्महाराजः शेते किन्तु नाहं स्वपिमि, श्वासे लीनोऽस्मि, वृद्धावस्थायाः शरीरमस्ति, उपवेशने कष्टं भवति, एतस्मात् एव अहं शयानः अस्मि, किन्तु युष्माभिः स्थिररूपेण ऋज्वासनेन चोपविश्य चिन्तने रन्तव्यम्। यावत् तैलधारावत् श्वासस्य तन्त्री संलग्ना न भवेत्, क्रमभङ्गो न भवेत्, अन्ये संकल्पाः मध्ये व्यवधानोत्पादनं कर्तुं न शक्नुयुः, तावत् सततं संलग्नता विधानं साधकस्य धर्मः अस्ति। मम श्वासस्तु वेणुवत् स्थिरो वर्तते। एतदेव कारणम् अस्ति यत् अनुयायिभिः कर्म कारयितुं स महापुरुषः अपि सम्यग् रूपेण कर्मणि प्रवर्तते। जिस गुण को सिखावै, करके उसे दिखावै। इत्थं स्वरूपस्थ महापुरुषाणां कर्तव्यमस्ति यत् स्वयं कर्म कुर्वाणाः साधकान् अपि आराधनायां नियोजयेयुः। साधकाः अपि श्रद्धापूर्वकम् आराधनायां रताः स्युः, किन्तु ज्ञानयोगी स्यात् अथवा समर्पितभावः निष्कामकर्मयोगी भवेत्। साधके साधनायाः अहङ्कारः न अंकुरेत्। कस्य माध्यमेन कर्माणि भवन्ति तस्य विधाने किमस्ति कारणम्? अत उपरि
श्रीकृष्णः करोति प्रकाशम्। प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहंकार विमूढात्मा कर्ताहमिति मन्यते। आरंभतः समाप्तिपर्यन्तं कर्माणि प्रकृतेः गुणैः निष्पाद्यन्ते। पुनरपि अहंकाराक्रान्तः मूढपुरुषः अहं कर्तास्मि इत्थं मन्यते। इदं कथं कल्पयेत् यत् आराधना प्रकृतिः गुणानां द्वारेण भवति? इत्थं कः ददर्श? इत उपरि कथयति कृष्णः। तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणा गुणेषु वर्तन्ते इति मत्वा न सज्जते। हे महाबाहो, गुणकर्मणः विभागं तत्त्ववित् नाम परमतत्त्व परमात्मज्ञातारः महापुरुषाः अपश्यन्। सम्पूर्णगुणाश्च गुणेषु वर्तन्ते इत्थं मत्वा ते गुणकर्मणोः कर्तृत्वे आसक्ताः न भवन्ति। अत्र तत्त्वस्य अर्थः परमतत्त्व परमात्मा अस्ति, न तु 25 तत्त्वानि यथा जनाः गणयन्ति। योगेश्वर श्रीकृष्णस्य उपदेशे तत्त्वम् एकमात्र परमात्मा अस्ति, नापरं किमपि तत्त्वम्। गुणान् पारयित्वा परमतत्त्व परमात्मनि स्थितः महापुरुषः गुणानुसारेण कर्मविभाजनं पश्यति। तमोगुणो भविष्यति यदा, तदा तस्य कार्यं भविष्यति आलस्यं, निद्रा, प्रमादः, कर्मणि प्रवृत्तेः पलायनस्य स्वभावः। राजसी गुणाः स्थास्यन्ति चेत् आराधनायां प्रवृत्तिः, शौर्यं, स्वामिभावयुतं कर्म भविष्यति। सात्विकगुणस्य च कार्यरते सति ध्यानं, समाधिः, अनुभवोपलब्धिः, धारावाहिकचिन्तनं, सरलता च स्वभावे समायाति। गुणः परिवर्तनशीलः अस्ति। प्रत्यक्षदर्शी ज्ञानी पुरुष एव द्रष्टुं शक्नोति यत् गुणानुरूपं कर्मणाम् उत्कर्षम् अपकर्षं चापि भवति। गुणाः स्वकार्यं कारयन्ति, अर्थात् गुणाः गुणेषु वर्तन्ते इत्थं बुद्ध्वा स प्रत्यक्षद्रष्टा कर्मणि आसक्तः न भवति। किन्तु ये गुणं लङ्घितुं न शक्नुयुः ते साम्प्रतं पथि एव वर्तन्ते। तैः कर्मण्यासक्तत्वेन भवितव्यम्। अतएव प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृत्स्नविदो मन्दान् कृत्स्नविन्न विचालयेत्। प्रकृतिगुणैर्मोहिताः पुरुषाः गुणकर्मणोर्मध्यतः क्रमशः निर्मलगुणेषु प्रोन्नतिं दृष्ट्वा तेषु आसक्ताः भवन्ति। तान् सम्यक् बोधवञ्चितान् मन्दान् नाम शिथिलप्रयत्नयुतान् जनान् सम्यक् अवबोद्धारः ज्ञानीजनाः चलायमानं न कुर्युः, तान् हतोत्साहितान् न कुर्युः, प्रत्युत प्रोत्साहनं दद्युः। कुतो हि कर्म कृत्वा एव तैः नैष्कर्म्यस्य स्थितिः प्राप्तव्या अस्ति। स्वशक्तिस्थित्योः आकलनं कृत्वा कर्मणि प्रवर्तमानानां
ज्ञानिनां साधकानाम् अस्ति कर्तव्यं यत् कर्माणि गुणानाम् अनुदानं मन्येयुः। आत्मानं कर्तारं मत्वा अहङ्कारिणः न भवेयुः। निर्मलगुणानां प्राप्तौ अपि तेषु आसक्तः न स्युः। किन्तु निष्कामकर्मयोगिनां कृते कर्मगुणयोः विश्लेषणे समयप्रदानस्य न कापि आवश्यकता। तेन तु समर्पणेन सह कर्म करणीयम् अस्ति। कः गुणः आयाति, कश्च याति, एतदेव लोकमिष्टस्य दायित्वम् अस्ति। गुणानां परिवर्तनं क्रमानुक्रमेणोत्थानम् एव इष्टावदानं ज्ञेयम्। कर्म सम्पादनं चापि तस्य अवदानं मन्तव्यम्। अतः कर्तृत्वस्याहङ्कारस्य वाथवा गुणेषु आसक्तिः संभावनायाः समस्या तदर्थं न भवति। यदा हि स अनवरतं संलग्नो भवति। इत उपरि युद्धस्य स्वरूपं वर्णयन् श्रीकृष्णः कथयति। मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः। अतएव अर्जुन, त्वम् अध्यात्मचेतसा नाम अंतरात्मनि चित्तस्य निरोधनं कृत्वा ध्यानस्थो भूत्वा सर्वाणि कर्माणि मयि समर्प्य निराशः सन् ममतारहितः सन् संतापरहितो भूत्वा युद्धं कुरु। यदा चित्तं ध्याने स्थितमस्ति लेशमात्रमपि न आशाप्रभावः, न कर्मणि ममत्वं, न असफलतायाः संतापः, तदा सः पुरुषः कीदृशं युद्धं करिष्यति? यदा सर्वतः चित्तं समाहृत्य हृदयदेशे निरुद्धो भवन् प्रतीयते, तदा स किमर्थं युद्धं करिष्यति? केन करिष्यति? तत्रास्ति कः? वस्तुतः यदा भवान् ध्याने प्रवेशं करिष्यति तदैव युद्धस्य वास्तविकं स्वरूपं प्रत्यक्षम् आयाति। तदा कामक्रोधौ, रागद्वेषौ, आशातृष्णि इत्यादीनां विकाराणां समूहः विजातीयाः प्रवृत्तयः याः कुरु कथ्यन्ते संसारे प्रवृत्तिं ददानाः वर्तन्ते। बाधारूपेण भयङ्करम् आक्रमणं कुर्वन्ति। अलम् एतेषां पारङ्गमनम् एव युद्धम् अस्ति। एतान् निर्मूलयन् सन् अन्तरात्मनि विलीनीकरणं ध्यानस्थी भवनम् एव यथार्थयुद्धम् अस्ति। इत उपरि पुनः बलम् अर्पयति कृष्णः। ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः। अर्जुन, यः कश्चित् मनुष्यः दोषदृष्टिमुक्तो भूत्वा श्रद्धाभावसमर्पणयुतः भूत्वा सदा ममोक्तमतानुसारेण प्रवर्तते यत् युद्धं कुरु, ते पुरुषा अपि सम्पूर्णकर्मभिर्मुक्ता भवन्ति। योगेश्वरस्य इदम् आश्वासनं कस्मैचित् हिन्दवे, मुसलमानाय, ईसाईजनाय नास्ति, प्रत्युत मानवमात्रहिताय अस्ति। तस्य मतमस्ति युद्धं कुरु।
एतेनैतत् प्रतीयते यत् अयम् उपदेशः युद्धकामेभ्यः आसीत्। अर्जुनस्य समक्षं सौभाग्यतः विश्वयुद्धस्य आयोजनम् आसीत्। भवतः समक्षं तु न किमपि युद्धम् अस्ति। भवान् गीतायाः उपदेशानुश्रवणे कथं सन्ति संलग्नाः? कुतो हि कर्मणो मुक्तेः उपायं तु युद्धकर्तॄणां कृते एव अस्ति, किन्तु नैतत् किमपि। वस्तुतः इदं युद्धम् अन्तर्देशस्य अस्ति। क्षेत्रक्षेत्रज्ञयोः, विद्याविद्ययोः, धर्मक्षेत्रकुरुक्षेत्रयोः सङ्घर्षः अस्ति। भवान् यथा यथा चित्तस्य निरोधं करिष्यति, विजातीयप्रवृत्तयः बाधारूपेण प्रत्यक्षम् आयान्ति, भयङ्करम् आक्रमणं कुर्वन्ति। तस्य शमनं कुर्वन् चित्तस्य निरोधनम् एव युद्धम् अस्ति। यः दोषदृष्टिविरहितः सन् श्रद्धया सह अस्मिन् युद्धे प्रवृत्तः भवति, स कर्मबन्धनात् जन्ममरणात् सम्यक् प्रकारेण अवकाशं प्राप्नोति। यः अस्मिन् युद्धे प्रवृत्तः न भवति, तस्य का गतिर्भवति? अत उपरि कथयति कृष्णः। ये त्वेतदभ्यसूयन्तो नानुतिष्ठन्ति मे मतम्, सर्वज्ञानविमूढांस्तान् विद्धि नष्टान् चेतसः। ये दोषदृष्टिवन्तः अचेतसः नाम मोहनिशायाम् अचेताः जनाः ममास्य मतानुसारं न वर्तन्ते, अर्थात् ध्यानस्थो भूत्वा आशा ममता संतापमुक्तो भूत्वा ससमर्पणं युद्धं न कुर्वन्ति, सर्वज्ञानविमूढान् नाम ज्ञानपथे सर्वथा मोहितान् जनान् त्वं कल्याणात् भ्रष्टान् अवगच्छ। यत् इदं सत्यमस्ति तदा जनाः कथं न कुर्वन्ति? अत उपरि ब्रवीति कृष्णः। सदृशं चेष्टते स्वस्याः प्रकृतेर्ज्ञानवानपि, प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति। सर्वे प्राणिनः स्वप्रकृतिं प्राप्नुवन्ति। स्वभावपरवशो भूत्वा कर्मणि भागं लभन्ते। प्रत्यक्षदर्शी ज्ञानी जनः अपि स्वप्रकृत्यानुसारेण चेष्टां करोति। प्राणिनः स्वकर्मणि वर्तन्ते, ज्ञानिनश्च स्वस्वरूपे। यथा यस्य प्रकृतेः प्रभावः अस्ति तद्वद् एव स कार्यं करोति। इदं स्वयं सिद्धम् अस्ति। अत्र निराकरणं कोऽपि किं करिष्यति? इदमेवास्ति कारणं यत् सर्वे जनाः मम मतानुसारेण प्रवर्तितुं न सक्षमाः। ते आशा ममता संताप राग द्वेषाणां च त्यागं कर्तुं न क्षमन्ते। येन कर्मणः सम्यगाचरणं न पूर्यते। इदमेवाधिकं स्पष्टयन् द्वितीयं कारणं वदति। इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्न वशमागच्छेत् तौ ह्यस्य परिपन्थिनौ। इन्द्रियेषु तथा इन्द्रियभोगेषु च रागद्वेषौ स्थितौ विद्यते। अनयोः वशे न स्थातव्यम्।
कुतो हि अस्मिन् कल्याणमार्गे कर्म मुक्ति प्राप्तिकारिकायां प्रणाल्याम् इमे रागद्वेषादयश्च शत्रवः सन्ति। आराधनायाः अपहरणं कुर्वन्ति इमे। यदा शत्रवः अन्तराले वर्तन्ते तदा बाह्ये कः केन किमर्थं योत्स्यते? शत्रवः तु इन्द्रियभोगयोः संसर्गे सन्ति, अन्तःकरणे वर्तन्ते। अतः इदं युद्धम् अपि अन्तःकरणस्य युद्धम् अस्ति। कुतो हि शरीरमेव क्षेत्रं यस्मिन् सजातीय विजातीय द्विविधाः प्रवृत्तयः विद्या अविद्या च निवसतः, ये मायायाः द्वे अङ्गे स्तः। एतासां प्रवृत्तीनां पारकरणं सजातीय प्रवृत्तिं संसाध्य विजातीय प्रवृत्तेः समाप्तिकरणम् एव युद्धम् अस्ति। विजातीय प्रवृत्तेः समापनान्ते सजातीयस्य उपयोगः समाप्तः भवति। स्वरूपस्य स्पर्शं कृत्वा सजातीयस्य अपि विलयः। इत्थं प्रकृतेः पारङ्गमनं युद्धम् अस्ति, यद् ध्याने सम्भवम् अस्ति। रागद्वेषयोः समापने समयो याति। अतएव बहवः साधकाः क्रियां विहाय सहसा महापुरुषाणामनुकरणं कर्तुम् आरभन्ते। योगेश्वरः कृष्णः अस्मात् समाधानं करोति। श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठिता। स्वधर्मे निधनं श्रेयः परधर्मो भयावहः। एकः साधकः 10 वर्षपूर्वमेव साधनायाम् अस्ति संलग्नः, अपरः तु अद्यैव साधनायां प्रविशति। उभयोः क्षमते न समाने भविष्यतः। प्रारम्भिकः साधकः यदि अपरस्य साधकस्य अनुकरणं करोति तर्हि स विनश्यति। अत उपरि श्रीकृष्णः ब्रूते यत् सम्यक् प्रकारेण परिपालितस्य आचरितस्य च अन्यधर्मापेक्षया गुणहीनः अपि स्वधर्म अधिकोत्तमः। स्वभावतः समुत्पन्नकर्मणि प्रवृत्तेः क्षमतैव स्वधर्मः समुच्यते। स्वक्षमतानुसारेण कर्मणि प्रवृत्तौ जाते सति साधकः एकस्मिन् दिने पारयिष्यति। अतः स्वधर्माचरणे मरणमपि कल्याणकारकं भवति। यतः साधनवञ्चितो भविष्यति, प्राप्ते शरीरे तत एव पुनः प्रारम्भो भविष्यति। आत्मा तु म्रियते नहि। शरीरस्य वस्त्रपरिवर्तनेन भवतः बुद्धिविचाराश्च न परिवर्तन्ते। उत्तरवर्तिनामिव अभिनयेन साधकः भयं प्राप्स्यति। भयं तु प्रकृतौ जायते, न तु परमात्मनि। प्रकृतेः आवरणञ्च अत्यधिकं सघनं भविष्यति। अस्मिन् भगवत्पथे अनुकरणस्य बाहुल्यम् अस्ति। पूज्य महाराजाः एकदा आकाशवाणीम् अश्रौषेत् यत् अनुसूयया गत्वा निवासं विधेहि। तदा जम्मूतः चित्रकूटम् आययौ। अनुसूयायाः च घोरे कान्तारे निवासं कर्तुमारेभे। अनेके महात्मनः तेन पथा गतागतं कुर्वन्ति स्म। एकेन अवलोकितं यत् परमहंसः दिगम्बरः नग्नः निवसति, तस्य सम्मानमस्ति। तदा त्वरितमसौ महात्मा कौपीनं प्रक्षिप्तवान्। दण्डकमण्डलुञ्च एकस्मिन् काले
एकस्मै महात्मने प्रदाय स्वयमपि दिगम्बरः बभूव। किञ्चित् कालानन्तरं समागत्य अवलोकितवान् यत् परमहंसः सामान्यैः जनैः साकं वार्तालापं करोति, अपशब्दं नाम गालिप्रदानं च विदधाति। महाराजम् आदेशः अमिलत् यत् भक्तानां कल्याणाय किमपि ताडनमपि देया। अस्य पथः पथिकानामुपरि निरीक्षणं कार्यम्। महाराजस्य अनुकरणं कृत्वा असौ अपि गालिप्रदानं कर्तुम् आरब्धवान्, किन्तु जनाः तत् प्रतीकाररूपेण किञ्चिदपि प्रयुज्यन्ते स्म। महात्मा उदीरितुमारेभे न तत्र कोऽपि किमपि वदति स्म, अत्र तु प्रत्युत्तरं यच्छन्ति। 1-2 वर्षानन्तरं परावृतस्तु दृष्टवान् परमहंसः तूलगर्भासनम् अलङ्करोति। जनाः व्यजनं चालयन्ति, चवरं दोलयन्ति। सोऽपि काननस्यैवैकं तख्ताभिधानं काष्ठासनम् आनयत्, तूलगर्भासनं च व्यस्तारयत्। अनुचरद्वयं व्यजनचवरयोः चालनाय नियोजितवान्। प्रति सोमवासरे मेला लगितुं प्रारम्भः अभवत्। यत् कश्चित् पुत्रं कामयेत् तर्हि 50 रूप्यकाणि दद्यात्, कन्यां कामयेत् चेत् 20 रूप्यकाणि यच्छेत्। किन्तु उघर हि अन्तनहो हि निबाहु। एकस्मिन्नेव मासान्तरे वराटिकाद्वयस्य मूल्यं प्राप्य प्रस्थितः। अस्मिन् भगवत्पथे अनुकरणं न चलति। साधकेन स्वधर्मानुचरणमेव समाश्रयणीयम्। कोऽस्ति स्वधर्मः? 2 अध्याये श्रीकृष्णः स्वधर्मस्य नाम जग्राह यत् स्वधर्ममपि दृष्ट्वा त्वं युद्धं कर्तुं योग्यः असि। क्षत्रियस्य कृते एतदधिकः कल्याणकरः मार्गः न विद्यते। स्वधर्मे अर्जुनः क्षत्रियरूपेण प्राप्यते। संकेतं दत्तवान् यत् अर्जुन योऽस्ति ब्राह्मणः वेदोपदेशस्तेषां कृते क्षुद्रजलाशयतुल्योऽस्ति। त्वं वेदादुपरि चर, ब्राह्मणो भव, अर्थात् स्वधर्मे परिवर्तनं संभवम् अस्ति। तत्र पुनरुक्तवान् रागद्वेषयोः वशे मा भूः, एनं छिन्धि। स्वधर्मः श्रेयस्करः अस्ति। अस्य अयम् आशयः नास्ति यद् अर्जुनः ब्राह्मणस्य अनुकरणं कृत्वा तद्वत् वेशभूषां रचयेत्। एकमेव कर्मपथं महापुरुषः श्रेणीचतुष्टयेषु विभाजितवान्। निकृष्टः, मध्यमः, उत्तमः, अत्युत्तमः च। एतत् श्रेणीसाधकानां कृते क्रमशः शूद्रः, वैश्यः, क्षत्रियः, ब्राह्मणः इति संज्ञां दत्तवान्। शूद्रश्रेणी क्षमतातः कर्मारम्भः भवति। साधनक्रमे च स एव साधकः ब्राह्मणत्वम् आप्नोति। अतः अपि अग्रे यदा स परमात्मनि प्रवेशं लभते तदा न ब्राह्मणः, न क्षत्रियः, न वैश्यः, न शूद्रः, चिदानन्दरूपः शिवः केवलोऽहम् स वर्णादुपरि प्रतिष्ठितो भवति। एतदेव श्रीकृष्णः अपि कथयति यत् चातुर्वर्ण्यं मया सृष्टं, नाम चतुर्णां वर्णानां मया रचना कृता। तर्हि किं जन्माधारेण मनुष्यान् विभाजितवान्? नहि, गुणकर्म विभागशः, नाम गुणानाम् आधारेण कर्म विभाजनं कृतम्। कीदृशं तत्कर्म? किं सांसारिकं कर्म? श्रीकृष्णः कथयति नियतं कर्म। किमस्ति नियतं कर्म? तदस्ति यज्ञस्य प्रक्रिया, यस्मिन् भवति श्वासस्य प्रश्वासे हवनं, प्रश्वासस्य
श्वासे हवनम् इन्द्रियसंयमादयः। यस्य शुद्धार्थः अस्ति योगसाधनाराधना आराध्य देवं यावत् प्रापयित्री विधिविशेष एव आराधना समुच्यते। एषा आराधना कर्मैव श्रेणीचतुष्टयेषु विभाजिता। यादृशक्षमतायुक्तो पुरुषो भवेत् तं तच्छ्रेणीतः आरम्भः करणीयः। एतदेव सर्वेषां स्वकः स्वधर्मः अस्ति। यदि सः अग्रेवर्तिनाम् अनुकरणं करिष्यति तदा भयं लप्स्यते, सर्वथा तु नष्टो न भविष्यति। कुतो हि अस्मिन् बीजनाशस्तु न भवति। आम्, स प्रकृतिप्रभावतः भयाक्रान्तः दयनीयः च अवश्यं भविष्यति। शिशुकक्षायाः छात्रः स्नातककक्षायां पठितुम् आरभेत चेत् तदा किं स्नातकः भवितुं शक्ष्यति? स प्रारम्भिकवर्णमालाज्ञानतः अपि वञ्चितः भविष्यति। अर्जुनः प्रश्नं करोति, यन्मनुष्यः स्वधर्मस्याचरणं कस्मात् न हि कर्तुं पारयति? अर्जुन उवाच, अथ केन प्रयुक्तोऽयं पापं चरति पूरुषः अनिच्छन्नपि वार्ष्णेय बलादिव नियोजितः। श्री कृष्ण, पुनरयं पुरुषः बलाद् आकृष्य प्रवृत्तवत् अनिच्छन्नपि कस्य प्रेरणया पापमाचरति? भवतः मतानुसारेण कथं न चलितुं पारयति? अत उपरि श्रीकृष्णः ब्रूते। श्रीभगवानुवाच, काम एष क्रोध एष रजो गुणसमुद्भवः महाशनो महापाप्मा विद्येनमिह वैरिणम्। अर्जुन, रजोगुणाद् उत्पन्नः अयं कामः क्रोधः च अग्निवत् भोगानां भोगे न कदापि तृप्तिम् आप्नुवन् घोरपापिनौ स्तः। कामक्रोधौ रागद्वेषयोः पूरकौ स्तः। साम्प्रतमेव मया यस्य चर्चा कृता आसीत् अस्मिन् विषये त्वं तौ द्वौ शत्रु अवबुध्यस्व। साम्प्रतम् एतयोः प्रभावं वर्णयति। धूमेनाव्रियते वह्निः यथादर्शो मलेन च यथोल्बेनावृतो गर्भः तथा तेनेदमावृतम्। येन प्रकारेण धूमाद् अग्निः मलाद् दर्पणं पिहितं भवति, यथा जेरेणावृतः गर्भगतः शिशुः पिहितो भवति, तद्वत् कामक्रोधादिविकारैः इदं ज्ञानं पिहितमस्ति। आर्द्रं काष्ठं प्रज्वलिते सति धूम्रमेव धूम्रं जनयति। काष्ठे स्थितः अपि अग्निः ज्वालाशिखारूपं न दधाति। मलपिहितदर्पणे यथा प्रतिबिम्बः न स्पष्टायते, झिल्यावरणेन यथा गर्भः आवृतो भवति, तथैव विद्यमानेषु एतेषु विकारेषु परमात्मनः प्रत्यक्षं ज्ञानं न भवति।
आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणानलेन च। कौन्तेय, अग्निवत् भोगैः अतृप्तः ज्ञानिनां सहज वैरिणा पूर्वोक्तेन कामेन ज्ञानं पिहितमस्ति। साम्प्रतं तु श्रीकृष्णेन कामक्रोधौ द्वौ वैरिणौ वर्णितौ। प्रस्तुतश्लोके स केवलम् एकस्य शत्रोः कामस्य नाम गृह्णाति। वस्तुतः कामे क्रोधः अन्तर्भवति। सम्पन्ने कार्ये क्रोधः समाप्तः भवति, किन्तु कामना न कदापि समाप्तिं गच्छति। कामनापूर्तौ आगते व्यवधाने क्रोधः पुनः जागर्ति। कामस्य अन्तराले क्रोधः अपि निहितः अस्ति। अस्य शत्रोः निवासः क्व अस्ति? कुत अस्य भवेद् अन्वेषणम्? ज्ञाते सति निवासे अमुं समूलं विनष्टं कर्तुं सुविधालाभः भविष्यति। अत उपरि श्रीकृष्णः कथयति, इन्द्रियाणि मनो बुद्धिः अस्याधिष्ठानमुच्यते एतैर्विमोहयत्येष ज्ञानमावृत्य देहिनम्। इन्द्रियाणि मनः बुद्धिश्च अस्य निवासस्थाने कथ्येते। अयं कामः मनोबुद्धीन्द्रियद्वारेण ज्ञानमाच्छाद्य जीवात्मानं मोहगर्ते पातयति। तस्मात् त्वमिन्द्रियाण्यादौ नियम्य भरतर्षभ पाप्मानं प्रजह्येनं ज्ञानविज्ञाननाशनम्। अतएव अर्जुन, त्वं पूर्वम् इन्द्रियाणि नियम्य संयतं कुरु। कुतो हि शत्रुत्वस्य अन्तराले लुक्कायितोऽस्ति। स त्वच्छरीरान्तराले वर्तते। बहिरन्वेषणेन स कुत्रापि न मेलिष्यति। अयं हृदयदेशस्य अन्तर्जगतः सङ्ग्रामः अस्ति। इन्द्रियाणि वशे कृत्वा ज्ञानविज्ञानयोः प्रध्वंसकम् एतं पापिनं कामं मारय। कामस्तु ऋजुरूपेण नियन्त्रणे न आगमिष्यति। अतः विकाराणां निवासस्थानोपरि एव आक्रमणं कुरु। इन्द्रियाणि संयतं विधेहि। किन्तु इन्द्रियाणि मनश्च संयतकरणं कठिनम् अस्ति। किम् अहमिदं कार्यं कर्तुं शक्ष्यामि? अत उपरि कृष्णो भवतः सामर्थ्यं वर्णयं प्रोत्साहयति। इन्द्रियाणि पराण्याहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धेः परतस्तु सः। अर्जुन, अस्मात् शरीरात् त्वम् इन्द्रियाणि पराणि सूक्ष्मानि बलयुतानि च जानीहि। इन्द्रियेभ्यः परं मनः वर्तते। इदं मनः इन्द्रियेभ्यः अपि बहु बलयुक्तमस्ति। मनसः परा बुद्धिः अस्ति। यश्च बुद्धेः अपि परम् अस्ति स एव तवात्मा अस्ति। स एव त्वम् असि। एतदर्थम् इन्द्रियाणां मनसः बुद्धेः च निरोधकरणे त्वं समर्थोऽसि।
एवं बुद्धेः परं बुद्ध्वा संस्तभ्यात्मानमात्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम्। अनेन प्रकारेण बुद्धितः परं सूक्ष्मं बलवन्तं च आत्मानं ज्ञात्वा आत्मबलं ज्ञात्वा बुद्धिद्वारेण स्वमनः वशीकृत्वा अर्जुन इमं कामरूपं दुर्जयं शत्रुं जहि। स्वशक्तिम् अनुभूय अमुं दुर्जयं शत्रुं जहि। इन्द्रियाणां माध्यमेन आत्मानं मोहयति तर्हि स्वबलम् अवबुद्ध्य आत्मानं बलवन्तं मत्वा कामरूपिणं शत्रुं मारय। नास्ति आवश्यकता कथनस्य यद् अयं शत्रुः आन्तरिकः अस्ति, युद्धम् अन्तर्देशस्य अपि च अस्ति। निष्कर्षः। अधिकांशतः गीताप्रेमिणः व्याख्यातारः अमुम् अध्यायं कर्मयोगसंज्ञाम् अददत्, किन्तु नैतत्सङ्गतम्। द्वितीये अध्याये योगेश्वरः कर्मणः नाम गृहीतवान्। स कृष्णः कर्मणः महत्त्वस्य प्रतिपादनं कृतवान्। तस्मिन् कर्मजिज्ञासाम् अजागरीत्। अस्मिन् अध्याये च कर्मणः परिभाषा प्रतिपादिता यत् यज्ञस्य प्रक्रियैव कर्म अस्ति। सुस्पष्टम् अस्ति यत् यज्ञः काचित् निर्धारिता दिशा अस्ति। अतः व्यतिरिक्तं यत् किञ्चित् कर्म निष्पाद्यते तदस्य लोकस्य बन्धनम् अस्ति। श्रीकृष्णः यद् वक्ष्यति तत् कर्म मोक्षसे अशुभात् नाम संसारबन्धनात् मुक्तिदापयितृकर्म अस्ति। श्रीकृष्णः यज्ञस्य उत्पत्तिम् अवर्णयत्। अयं किं ददाति? तस्य विशेषतानां चित्रणं चकार। यज्ञं विधातुं बलम् अददात्। तेनोक्तम् एतस्य यज्ञस्य प्रक्रियैव कर्म अस्ति। ये न कुर्वन्ति ते पापायुषः आरामकामाः व्यर्थं जीवन्ति। पुराकाले प्रादुर्भूताः महर्षयः अपि अस्य विधानं कृत्वैव निष्कर्मसिद्धिं प्राप्नुयुः। ते आत्मतृप्ताः सन्ति। तेषां कृते कर्मावश्यकता न वर्तते। पुनरपि पृष्ठानुवर्तिनां कृते मार्गदर्शनार्थं तेपि कर्मणि सम्यक् प्रकारेण रताः भवन्ति। तैः महापुरुषैः सह कृष्ण आत्मानम् अतोलयत्। यत् कर्मविधानात् ममापि नास्ति किमपि प्रयोजनम्, किन्तु पृष्ठानुगामिनां हिताय अहं कर्म कुर्वन् वर्ते। श्रीकृष्णः विस्पष्टं स्वपरिचयं दत्तवान् यत् असौ एकः योगेश्वरः आसीत्। स कर्मप्रवृत्तसाधकान् चलायमानं कर्तुं न्यवारयत्। कुतो हि कर्म कृत्वैवासौ साधकः स्थितिं प्राप्स्यति। चेन्न करिष्यति तदा विनश्यति। अस्य कर्मणः विधानाय ध्यानस्थः भूत्वा युद्धं करणीयम् अस्ति। नेत्राणि पिहितानि सन्ति। इन्द्रियेभ्यः परावृत्य चित्तस्य निरोधः परिपक्वः तदा कीदृशं युद्धम्? तस्मिन् समये कामक्रोधौ रागद्वेषौ बाधकौ भवतः। एतासां विजातीय प्रवृत्तीनां पारं गमनम् एव युद्धम् अस्ति। आसुरी सम्पदः कुरुक्षेत्रात् विजातीय प्रवृत्तीनां शनैः शनैः निवारणं कुर्वन् ध्यानस्थितिः युद्धम् अस्ति। वस्तुतः ध्यानमेव युद्धम् अस्ति।
अयमेव अस्य अध्यायस्य सारांशः अस्ति। यस्मिन् न कर्मणः वर्णनं न च यज्ञस्य, यदि यज्ञः बुद्धिपथम् आयाति तदा कर्मावबोधः अपि सुगमः। इदानीं तु यावत् कर्मावबोधनं न कृतम्। अस्मिन् अध्याये केवलं स्थितप्रज्ञानां महापुरुषाणां प्रशिक्षणात्मकपक्षोपरि बलं दत्तम्। अयं तु गुरुजनानां कृते निर्देशः अस्ति। ते कदापि तत्कर्म न कुर्युः, पुनरपि न काचित् क्षतिः। एवम् अकृते सत्यपि तेषां न कोऽपि निजः लाभः। किन्तु ये साधकाः अधिकां परमगतिम् ईहन्ते तेषां कृते विशेषरूपेण किमपि उक्तमेव नहि। तदायं कर्मयोगः कथमस्ति? कर्मणः स्वरूपमपि न विस्पष्टम्। यत् विदधीत्, कुतो हि यज्ञस्य प्रक्रियैव कर्म अस्ति। इदानीं यावत् तेनैवैतद् उदीरितं, यज्ञस्य तु विवेचनं न अकरोत्। कर्मणः स्वरूपं क्व स्पष्टम् अभवत्? आम्, युद्धस्य यथार्थचित्रणं गीतायाम् अत्रैव मिलति। सम्पूर्णायां गीतायां दृष्टिपातं कुर्यान् चेत् तदा द्वितीये अध्याये कथितं यत् शरीरं नश्वरमस्ति, अतः युद्धं कुरु। गीतायां युद्धस्येदमेव सबलं कारणं वर्णितम्। अग्रे चलित्वा ज्ञानयोगस्य सन्दर्भे क्षत्रियस्य कृते युद्धमेव कल्याणस्य एकमात्र साधनं वर्णितम्। कथितवान् च यत् इयं बुद्धिः त्वदर्थं ज्ञानयोगस्य विषये वर्णिता। कीदृशी बुद्धिः? एतदेव यत् विजयपराजयोः उभयोः लक्ष्ययोः लाभः एव अस्ति। एवं बुद्ध्वा युद्धं कुरु। पुनश्च चतुर्थाध्याये कथितवान् यत् योगस्थो भूत्वा स्वहृदिस्थं स्वसंशयं ज्ञानरूपेण खड्गेन छिन्धि। स खड्गः योगे वर्तते। पंचमाध्यायतः आरभ्य दशमाध्यायं यावत् युद्धस्य चर्चापि न वर्तते। एकादशे अध्याये केवलम् एतदेवोक्तं यत् शत्रवः मम द्वारेण पूर्वमेव मारिताः सन्ति। त्वन्निमित्तो भूत्वा स्थिरो भव, यशः प्राप्तिं कुरु। इमे सर्वे तव मारणेन विनैव मारिताः सन्ति। मां प्रेरकत्वेन स्वीकरिष्यति। तानेतान् मृतानेव मारय। पंचदशमे अध्याये संसारः सुविरूढमूलयुतः पिप्पलवृक्षवत् वर्णितोऽस्ति, यस्मिन् असङ्गतरूपिणा शस्त्रेण कर्तयित्वा परमपदस्य अन्वेषणस्य निर्देशः समुपलब्धः। अग्रिमाध्यायेषु न युद्धस्य उल्लेखः। आम्, षोडशतमे अध्याये असुराणां चित्रणम् अस्ति, ये सन्ति नरकगामिनः। तृतीये अध्याये युद्धस्य विशदं चित्रणम् अस्ति। 30तमश्लोकतः 43तमश्लोकं यावत् तस्य युद्धस्य स्वरूपं, तस्य अनिवार्यता च, युद्धात् पराङ्मुखानां विनाशः, युद्धे मारितव्यानां शत्रूणां नामानि, तान् मारयितुं स्वशक्तेः आवाहनं, निश्चयरूपेण तान् विच्छिद्य प्रक्षेपणार्थं सबलम् उपादिदेश। अस्मिन् अध्याये शत्रूणां तथा तेषाम् आन्तरिकं स्वरूपं सुस्पष्टम् अस्ति, येषां कृते विनाशप्रेरणा प्रदत्ता। अतः ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु
ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे शत्रुविनाशप्रेरणा नाम तृतीयोऽध्यायः। इति श्रीमत्परमहंसपरमानन्दस्य शिष्य स्वामी अडगडानन्दकृते श्रीमद्भगवद्गीतायाः यथार्थगीताभाष्य